अयि सुधियः श्रोतारः हार्दिकं स्वागतम् अभिनन्दनं च भवतां समीषाम् आकाशवाण्याः श्रव्य संस्कृत पत्रिकायाः संस्कृत साप्ताहिक्याः नूतनेऽस्मिन् अङ्के अहमस्मि दिव्यानन्द झा। प्रियाः श्रोतारः, जानीमः वयं यत् पृथिव्यां विद्यमानेषु अनेकेषु रत्नेषु सुभाषितम् अन्यतमं विद्यते। अद्य एतादृशम् एव सुभाषितरत्नमेकम् आदाय उपस्थितास्ति मम सहयोगिनी लता। तर्हि श्रूयताम् भवद्भिः। अधीत्येदं यथा शास्त्रम् नरो जानाति सत्तमः धर्मोपदेशविख्यातम् कार्याकार्यम् शुभाशुभम्। जो व्यक्ति शास्त्रों के सूत्रों का अभ्यास करके ज्ञान ग्रहण करेगा उसे अत्यंत वैभवशाली कर्तव्य के सिद्धांत का ज्ञान होगा, उसे अच्छाई और बुराई का भी ज्ञान होगा और अंततः उसे सर्वोत्तम का भी ज्ञान होगा। अहो, उचितम् एव उक्तं किल। मित्राणि, सम्प्रति अग्रे सरामः प्रसङ्गप्रभागं प्रति। प्रभागेऽस्मिन् अद्य वयम् एकं भावपूर्णं देवीस्तवनं शृणुमः। तदिदं लयतालपूर्वकं गायति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। जय भगवती देवी नमो वरदे, जय भगवती देवी नमो वरदे, जय पाप विनाशिनी बहुफलदे, जय पाप विनाशिनी बहुफलदे, जय शुम्भ निशुम्भ कपालधरे, जय शुम्भ निशुम्भ कपालधरे, प्रणमामि तु देवी नरार्ति हरे, प्रणमामि तु देवी नरार्ति हरे, जय चन्द्र दिवाकर नेत्रधरे, जय चन्द्र निवाकर नेत्रधरे, जय पावक भूषित वक्त्रवरे, जय पावक भूषित वक्त्रवरे, जय भैरव देह निलीन परे, जय भैरव देह निलीन परे, जय अंधक दैत्य विशोष करे, जय अंधक दैत्य विशोष करे, जय भगवती देवी नमो वरदे, जय पाप विनाशिनी बहुफलदे, जय शुम्भ निशुम्भ कपालधरे, प्रणमामि तु देवी नरार्ति हरे। अहो, सुमधुरा देवी स्तुतिः। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थितः अस्ति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। विधानसभा निर्वाचनेषु भाजपादलेन प्रबलं जनसमर्थनं प्राप्तम्। उत्तरप्रदेशे, उत्तराखण्डे, गोवायां, मणिपुरे च भाजपादलेन विजयः अधिगतः। प्रधानमन्त्री नरेन्द्र मोदी अन्ये च वरिष्ठ भाजपा नेतारः जनेभ्यः धन्यवादं प्रकटितवन्तः। अपरत्र पञ्जाबे आम आदमी पार्टीति दलेन बहुमतं प्राप्तम्। प्रधानमन्त्री नरेन्द्र मोदी द्विदिवसीय गुजरात यात्रायां वर्तते। असौ शनिवासरे राष्ट्रिय रक्षा विश्वविद्यालय भवनं राष्ट्राय अर्पयिष्यति। सममेव विश्वविद्यालयस्य प्रथम दीक्षान्त समारोहे मुख्यातिथिरूपेण उपस्थितो भविष्यति। गुरुवासरे संसदः केन्द्रीयकक्षे युव संसत् महोत्सवः आयोजितः। कार्यक्रमस्य उद्घाटनसत्रं केन्द्रीयमन्त्रिणा अनुराग ठाकुरेण सम्बोधितम्। उक्तं च यत् युवानः समाजस्य राष्ट्रस्य च प्रगतये सहायकाः सन्ति। कार्यक्रमस्य समापनसत्रं
लोकसभाध्यक्षेण ओम बिडला इत्यमुना सम्बोधितम्। रूस यूक्रेन देशयोः सङ्घर्षमन्तरा विदेशमन्त्रिणोः मध्ये गुरुवासरे वार्ता सञ्जाता। देशद्वयस्य मध्ये आक्रमणानन्तरं प्रथमेयम् उच्चस्तरीया वार्ता अवर्तत। परम् अस्मिन् संवादे अपि सकारात्मकपरिणामः नैव आगतः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते संस्कृत संस्कृति सेवापरायणाः आचार्याः डॉक्टर बुद्धेश्वर षडङ्गी महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञानप्रवाहं प्रति षडङ्गीवराणां विचारान्। उत्कलप्रदेशे लब्धजन्मा बङ्गप्रदेशे च संस्कृतं सेवमानः नित्य नूतन साहित्य विरचनशीलः महर्षि बादरायण व्यास पुरस्कारेण सम्मानितः सुकविश्च आचार्यः बुद्धेश्वर षडङ्गी वर्यः अस्ति अद्य अस्माकं संवादातिथिः। आचार्य हार्दभावैः वाक्प्रसूनैश्च सुस्वागतं विधीयते भवतः आकाशवाण्याः संस्कृत साप्ताहिकी इति कार्यक्रमे। धन्यवादाः सुनील महोदयाः। आचार्य, स्वान्तः सुखाय सुललित संस्कृत काव्य प्रणयने भवान् आशुकविरूपेण अस्ति प्रख्यातः। मदीयः तावत् प्रश्नः प्रथमः यत् काव्य प्रस्फुरणं कथम् अचेतनं चेतनं करोति? किमस्ति वस्तुतः काव्य स्वरूपं भवतानुसारेण? स्वान्तः सुखाय लौकिक पदार्थ निरूपणाय च सुललित संस्कृत काव्यानां प्रणयनं प्राचीन कालात् अद्यावधि प्रचलति। तत्र काव्य प्रस्फुरणं यदा भवति तदा तु कवेः अन्तः हृदयतः तृतीय नेत्रेण यद् दृष्टं तदेव तत्र शब्दार्थमय रूपं दत्ते। यदा कवेः मुखारविन्दात् शब्दार्थमयी सरस्वती निर्गच्छति तदा प्रस्तरमपि तत्र वाक्यं वदति। शकुन्तला नाटके कालिदासेन शकुन्तलायाः चरितं वर्णनाकाले यदा पतिगृहं जाति तदा तु कर्णोः कथयति सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायतां केयं शकुन्तला या शकुन्तला पुष्पाणां मूले जलं न प्रदाय स्वयं न पिबति प्रियमन्ननापि स्नेहेन पल्लवं न चिनोति। अतएव कवेः दृष्टि तथैव भवति, न तु सामान्य दृष्टिः। स सर्वत्रैव परं ब्रह्मणः रसब्रह्मणः सत्ताम् अनुभवति। एतदर्थम् अचेतनं चेतनं कर्तुं स समर्थः भवति। काव्यस्य काव्यकर्तुश्च शाश्वती चमत्कृतिः निरूपिता भवता। तत् काव्यो रसास्वादकानां करोति मनोविनोदं निश्चयेन। आचार्य, भवान् उत्कलदेशीयायां भाषायाम् अपि काव्यसर्जनं करोति अप्रतिहतगत्या। संस्कृतस्य माधुरी प्रभावश्च कथं दृश्यते भवता तत्रत्य क्षेत्रीयासु भाषासु? बहु समीचीनं प्रश्नं भवता पृष्टम्। तत्र प्रश्ने भवन्तः वदन्ति उत्कलदेशीय साहित्ये कथं संस्कृत काव्य कवितानां प्रभावः। वस्तुतः कविः न किमपि न कस्यापि सीम्नि तिष्ठति। कवेः चिन्तनम् अत्र यथा भवति उत्कले तथा वङ्गे तथा उत्तरप्रदेशे तथा दक्षिणभारते तथा विदेशेऽपि कवेः चिन्तनं तु सर्वदा समानं भवति। एतदर्थं संस्कृतस्य कविः यथा लिखति यथा चिन्तयति कदाचित् उत्कलस्य कवि तथैव लिखति। अपि च बहु पुरातनी संस्कृतभाषा, अतः संस्कृतस्य यानि काव्यानि सन्ति महाकाव्यानि सन्ति तेषां प्रभावः सर्वासु भारतीयभाषासु वर्तते। किन्तु कदाचित् दृश्यते अस्माकं प्राचीनसंस्कृतभाषायां रचितं काव्यतत्त्वं पाश्चात्यकाव्यसाहित्ये अपि दृश्यते। यतोहि सर्वे एव चिन्तयन्ति कथंचित् रसानन्दप्राप्तिर्भवतु। एतदर्थम् अस्माकम् उत्कलीय साहित्ये बहुषु स्थलेषु संस्कृतस्य प्रभावः अस्ति। यथा धीरे घेन कानन रे कृष्ण विलम्बित वात्सल्य ममता घेनि भालु छन्ति मात। धीरे नाम अत्र धीर शब्दस्य प्रयोगः पण्डित इत्यस्मिन्। काननं नाम वनम्, कृष्ण कृष्ण, विलम्बित विलम्बित। पश्यन्तु अत्र प्रायशः 99% शब्दाः संस्कृतस्य। अतः सर्वत्रैव संस्कृतस्य प्रभावः अस्ति। पुनश्च कविः यत् पश्यति तत् उत्कले पश्यति, उत्तरप्रदेशे पश्यति,
विदेशे अपि पश्यति। एतदर्थं तदर्थं भाषा अपि तथैव व्यवह्रियते। प्रभावः सर्वत्रैव अस्ति। निश्चप्रचं भाषा वैविध्यमयं हि भारतम् संस्कृताधारितं च भवादृशानां कवीनां विचारसरणिः। आचार्य संस्कृतस्य एका सुख्याता शोधपत्रिका व्यासश्रीः भवता आरब्धा, तस्याश्च सम्पादकत्वं भवता एव नीयते। तद्विषयं ज्ञातुम् इच्छामि यत् संस्कृतशोधक्षेत्रे कीदृशं मौलिकं कार्यं साम्प्रतं युवभिः अनुसन्धातृभिः क्रियते, कीदृशं च अनुसन्धानपरं कार्यं भवत्सम्पादकमण्डलेन तत्र प्रकाश्यते। अस्तु, एतत्तु स्वतन्त्रतया एव मम कृते प्रश्नः। अहं मूलतः एव संस्कृतं पठामि। अहं जाने संस्कृतस्य स्थितिः यथा सुदृढ़ा भवति तथा भारतस्य स्थितिः विश्व साहित्ये सुदृढ़ा भविष्यति। भारतस्य सम्पत् नाम विवेकानन्दस्य भारती, या सम्पूर्ण विश्वे स्वतन्त्रतया एव स्थानं सृष्ट्वा अद्यापि भारतीयान् गौरवान्वितान् करोति। एतदर्थम् अस्माभिः वेदव्यासे महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केन्द्रस्य स्थापना कृता। तत्र लक्ष्यचतुष्टयं प्राचीनग्रन्थानां पुनः पुनः अनुशीलनं, विशेषतया रामायणस्य महाभारतस्य गीतायाः उपरि आलोचनाचक्रस्य आयोजनं, गवेषकाणां मनसि संस्कृतस्य कृते या चिन्ता आगच्छति स आङ्ग्लसाहित्यस्य भवतु, हिन्दी साहित्यस्य भवतु, संस्कृतस्य भवतु, स एव संस्कृतस्य कृते किं चिन्तयति। अत्र संस्कृतस्य नाम प्राचीन भारतीय साहित्यस्य कृते। एतदर्थम् अस्माभिः उक्तं यत् ए रेफर्ड जर्नल ऑफ इंडोलॉजी, इंडोलॉजी शब्देन एतद् व्याख्यातुं वयम् इच्छामः प्राचीन भारतस्य यत् गौरवं तत् गौरवम् उररीकृत्य कथं गवेषणं स्यात्। मनुना यदुक्तं स्वस्वचरित्रं सिख्येरन् पृथिव्यां सर्वमानवाः इति एव। अस्माकं साहित्ये यत्किमपि तथ्यं वर्तते तस्य सदा सर्वदा उपयोगिता वर्तते इति प्रकाशयितुम् एव व्यासश्री अस्माभिः स्थापिता। व्यासश्रीदानीं भारतवर्षस्य प्रख्यातयशस्का पत्रिका, विदेशे अपि अस्याः प्रभावः दृश्यते। इदानीं तत्र इम्पाक्ट् फैक्टर अपि अस्माभिः लब्धं, तत्र 5 पॉइंट किमपि दत्तम्। एतदर्थम् अत्र यानि पत्राणि प्रकाश्यन्ते तानि पत्राणि अवश्यमेव भारतीय दर्शनं, भारतीय साहित्यं, भारतीय काव्यम् उररीकृत्य अर्वाचीन गवेषण पद्धतिम् उररीकृत्य एव रचिताः सन्ति। अस्माकं संशोधन मण्डली अपि वर्तते, तया पूर्णतया संशोधितानि एव पत्राणि अत्र प्रकाश्यन्ते। भारतस्य कृते सदा सर्वदा सहायकं स्यात् नास्त्यत्र सन्देहस्य अवसरः। एतदर्थं यूजीसी केआर मध्ये अद्यापि व्यासश्री राराजते। धन्यवादः। आचार्य भवता स्वकीय काव्य कौमुदी द्वारा अनुसंधान समीक्षा द्वारा च नवीना दृष्टिः अस्ति प्रसारिता संस्कृत जगति। आकाशवाणी इति वाहिन्या समम् अस्य विशेष संवादाय अस्मत्पक्षतः भवते विज्ञाप्यन्ते धन्यता वचांसि। नमो नमस्ते। अस्तु, बहु शोभन अयं कार्यक्रमः। मत्कृते समय भवद्भिः कल्पितः, अतः अहं तावत् धन्योऽस्मि। भवतां सर्वेषां कृते धन्यवादम् अर्पयामि। आचार्याणां डॉक्टर बुद्धेश्वर षडङ्गी महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन्नपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी सुषमा कुमारी। केन्द्रीय संस्कृत विश्वविद्यालयस्य सर्वेषु परिसरेषु अद्य यावत् अखिल भारतीय शास्त्रीय प्रतिस्पर्धायाः चयनाय राज्यस्तरीया स्पर्धाः आयोज्यन्ते। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये 2 दिवसीया बिहार झारखंड राज्यस्तरीया शास्त्रीया स्पर्धा आयोज्यते। के.जे. सोमय्या परिसरस्थ मुम्बय्यां केन्द्रीय संस्कृत विश्वविद्यालये अन्ताराष्ट्रिय महिला दिवस समारोहः समायोजितः। समारोहेऽस्मिन् विश्वविद्यालयस्य अध्यक्षः, निदेशकः, कुलपतिः, अन्य च मान्याः शिक्षकाः उपस्थिताः आसन्। दिल्ली संस्कृत अकादमी दिल्ली सर्वकारः प्रवर्तमान वर्षाय संस्कृत प्रतियोगिता अंतर्गतं साक्षात् प्रणालिकया एकल श्लोक गायन प्रतियोगितायाः आयोजनं विधास्यति। अत्र प्रतियोगितायां विजेतृभ्यः पुरस्कार राशिः अपि प्रदास्यति।
एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, विदितमेव यन्मानवजीवने हासपरिहासस्य कियन्महत्त्वं विद्यते। अतः तथ्यमिदं मनसि निधाय अद्य बालमनोवल्लरी प्रभागे शृणुमः विनोदकणिकाः। ताश्च रुचिकरशैल्या प्रस्तूयन्ते साधना शर्मणा। बालाः, अद्य अहम् एकां विनोदकणिकां श्रावयामि। एकः पतिः उच्चैः स्वरे पत्नीं प्रति वदति, भो, मम स्नानाय उष्णं जलं शीघ्रम् आनय, अन्यथा। इदानीं पत्नी सक्रोधं वदति, अन्यथा भवान् किं करिष्यति? पतिः ससम्भ्रमं वदति, न किमपि न, किं करिष्यामि, शीतलैः जलैः एव स्नानं करिष्यामि। मनोविनोदकर्यः हास्यकणिकाः। साधु साधु। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी मैथिली भाषा संगमम्। प्रथमं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथम ग्रंथः कः अस्ति। पहला वाक्य है, संस्कृत व्याकरण का प्रथम ग्रंथ किसे माना गया है। मैथिली में संस्कृत व्याकरण केर पहिल ग्रंथ ककरा मानल गेल अछि। द्वितीयं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथमः ग्रंथः अष्टाध्यायी अस्ति। दूसरा वाक्य है, अष्टाध्यायी संस्कृत व्याकरण का प्रथम ग्रंथ है। मैथिली में अष्टाध्यायी संस्कृत व्याकरण केर पहिल ग्रंथ अछि। तृतीयं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां कः कृतवान्। तीसरा वाक्य है, अष्टाध्यायी की रचना किसने की। मैथिली में अष्टाध्यायी का रचना के करेलनि। चतुर्थं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां महर्षिः पाणिनिः कृतवान्। चौथा वाक्य है, अष्टाध्यायी की रचना पाणिनि ने की है। मैथिली में अष्टाध्यायी का रचना आचार्य पाणिनि कैलनि। पंचमं वाक्यमस्ति, महर्षि पतंजलि कृतं महाभाष्यं संस्कृत व्याकरणस्य द्वितीयं ग्रंथमस्ति। पांचवा वाक्य है, दूसरा संस्कृत व्याकरण का ग्रंथ पतंजलि कृत महाभाष्य है। मैथिली में संस्कृत व्याकरण केर दोसर ग्रंथ पतंजलि कृत महाभाष्य थिक। धन्यवादाः। संस्कृत भाषया सह मैथिली भाषायाः अयं संयोगः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपय घटनानाम् उल्लेखो विधीयते। मार्च मासस्य 7 दिनाङ्के आसीत् स्वतन्त्रता सेनानिनः राजनीतिज्ञस्य पण्डित गोविन्द वल्लभ पन्तस्य पुण्यतिथिः। मार्च मासस्य 8 दिनाङ्के आसीत् मेवाड़स्य राज्ञ्याः वीराङ्गनायाः कर्णावत्याः पुण्यतिथिः। अस्मिन्नेव मासे 10 दिनाङ्के आसीत् समाजसेविकायाः विदुष्याः कवयित्र्याश्च सावित्रीबाई फुले वर्यायाः जन्मदिवसः। सहृदयाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। कार्यक्रमम् इमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी sanskritabhikee@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।